वैनते सोमां पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्ता श्रीसूक्तजापिनां सरसिजनिलये सरोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं विष्णुपत्नी क्षमां देवी माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्तमश्रीदश्चिक्लीदयति विश्रुताः ऋकयः श्रियपुत्राश्च श्रीर्देवीर्देवतामताः ऋणरोगादिदारिद्र्यापापक्षुदपमृत्यवः भयशोकमनस्तापा नश्यन्तो मम सर्वदा या सा पद्मासनस्था विपुलगडितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिदा शुभ्रवस्त्रोत्तरीया।